हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा त्यत्तिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वे यद्भूतै यच्च भव्यम् उतामृतत्वस्येशानो यदन्नेनातिरोहति एतावानस्य महिमातो जायांश पुरुष पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयित पुरुषः पादोस्येह भवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराय जायत विराजो अधिपुरुषस्य जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासि दाज्यं ग्रीष्मम् इद्मं शरद्धविः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषै जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वऋतः संहृतं पृषदाजं पशुन्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वऋतः ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् यजु तस्मात् अजायता तस्मादश्वा अजायन्त एके चोभयादतः गावोह जज्ञिरे तस्मात् जाता अजावयः यत्पुरुषै व्यददु कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू का ऊरू पादा उच्येते ब्राह्मणोऽस्य मुखमासीदबाहू राजन्यकृतः उरु तदस्य यद्वेषं पद्भ्यां शूद्रो अजायता चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायता मुखाद् इन्द्राश्चग्निश्च प्राणात् वायुरजायता नाभ्या आसीदन्तरिक्षं शीर्ष्णौ द्यौ समवर्तता पद्भ्यां भूमिर्दिशश्रोतात् तथा लोकाः अकल्पयन् सप्तस्यासन् परिधयस्त्रिसप्तसमिधः कृतः देवा यज्ञं तन्वाना अबध्नन् पुरुषं पशुम् ॐ यज्ञेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः। हरि ओम।